यमुदा जहार शक्र प्रविद्वान् प्रतस्य तस्रः तमेवम् विद्वानमृतयः भवते नान्यपन्था अयनाय विद्यते सहस्रशेरुषम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वनारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान्नित्यम् विश्वनारायणगुम् हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवते पतिम् विश्वस्यात्मेश्वरगुम् शाश्वतगुम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरा ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्मतत्त्वम् नारायणः परः नारायणपराध्याताध्यानम् नारायणः परः यश्च किञ्चिज्जगत् सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगुम् समुद्रेन्तम् विश्वशम्भुवम् पद्मकोशप्रदेकाशगुम् हृदयम् चाप्यथोमुखम् अथो दिष्ट्यापि तस्यान्तेनाभ्यामुपतिष्ठते ज्वालमालाकुलम् भाते विश्वस्यायतनम् महत सन्ततकम् शिलाभिस्तुलम् वच्याकोशसन्निभम् तस्यान्ते शुसरगम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाच्यर्विश्वतामुखः स्वाग्रभुज्ञिवजन् तिष्ठन्नाहारमजरः कविः त्रियगोधमदस्यायैरस्मयस्तस्य सन्तता सन्तापयति स्वन्देहमापादनमस्तकः तस्य मध्ये वह्निशिका अणीयोर्वा व्यवस्थितः नीलोयतमज्जस्तादुज्ज्वल्लेकेव भास्वरा नीवारशोकवत्तन्वीपीता वा स्वच्छणोपमा तस्याशिखाया मज्जे परमा आत्मा व्यवस्थितः स ब्रह्मशिव सहरिसेन्द्रस्वाक्षरपरमस्वरान् योपाम् पुष्पम् वेद पुष्पवान् प्रजावान्पसमान् भवते चन्द्रमा वा अपाम् पुष्पम् पुष्पवान् प्रजावान्पसमान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते अग्निर्वा अपामायतनम् आयतनवान् भवते यो अग्नेरायतनम् वेद आयतनवान् भवते आपो वा अग्नेरायतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते वायुर्वा अपामायतनम् आयतनवान् भवते यो वायोरायतनम् वेद आयतनवान् भवते आपो वै वायोरायतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते असं वै तपन्नपामायतनम् आयतनवान् भवते यो मुष्यतवत आयतनम् वेद आयतनवान् भवते आपो वा अमुष्यतवत आयतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते चन्द्रमा वा अपामायतनम् आयतनवान् भवते यश्चन्द्रमस आयतनम् वेद आयतनवान् भवते आपो वै चन्द्रमस आयतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते नक्षत्राणि वा अपामायतनम् आयतनवान् भवते यो नक्षत्राणामायतनम् वेद आयतनवान् भवते आपो वै नक्षत्राणामायतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते पर्जन्यो वा अपामायतनम् आयतनवान् भवते यः पर्जन्यस्यायतनम् वेद आयतनवान् भवते आपो वै पर्जन्यस्यायतनम् आयतनवान् भवते एवम् वेद
शब्दोपामायतनम् वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनम् वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवम् वेद यो अत्सुनाभम् प्रतिष्ठिताम् वेद प्रत्येव तिष्ठते किम् तद्विष्णोर्बलमाहुः का दीप्ति किम् परायणम् एको यद्धारयद्देवः रेजते रोदसे बुभे पाताद्विष्णोर्बलमाहुः अक्षराद्दित्युच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् राजाधिराजाय प्रसंह्य साहिरे नमो भयम् वै श्रवणाय कुर्महे समे कामाम् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तःशरदिभूतेषु गुहायाम् विश्वमूर्तिषु त्वम् यज्ञस्त्वम् वषट्कारस्त्वमिन्द्रस्तगम् रुद्रस्त्वम् विष्णुस्त्वम् ब्रह्म त्वम् प्रजापतिः त्वम् तदापहापोजो धीरसोऽमृतम् ब्रह्म भूर्भुवत्सवरम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिव सदटकम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहे तन्ना विष्णुप्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहे तन्ना रुद्रप्रचोदयात् मरिहि ॐ धाता परस्ताद्यमुदा जहारा शक्र प्रविद्वान् प्रतिश्चतस्रः तमेवम् विद्वानमृतयः भवते नान्यः पन्था अयनाय विद्यते सहस्रशेरुषम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वन्नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान्नित्यम् विश्वन्नारायणगुम् हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवते पतिम् विश्वस्यात्मेश्वरगुम् शाश्वतगुम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्मतत्त्वम् नारायणः परः नारायणपराध्याताध्यानम् नारायणः परः यश्च किञ्चिज्जगत् सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगुम् समुद्रेन्तम् विश्वशम्भुवम् पद्मकोशप्रदीकाशगुम् हृदयम् चाप्यथोमुखम् अथो निष्ट्यापि तस्यान्तेनाभ्यामुपरिष्ठते ज्वालमालाकुलम् भाते विश्वस्यायतनम् महत् सन्ततकम् शिलाभिस्तुलम् वच्याकोशसन्निभम् तस्यान्ते शशरगम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाच्यर्विश्वतामुखः स्वाग्रभुज्युवजन् तिष्ठन्नाहारमजरः कविः त्रियगोधमदस्यायैरस्मयस्तस्य सन्तता सन्तापयति स्वम् देहमापादलमस्तकः तस्य मध्ये वह्निशिका अणीया ఏకే తెలుగు మీడియాకి స్వాగతం సుస్వాగతం. ఈరోజు మన ఏకే తెలుగు మీడియా సాయం కొలివాడలోని హనుమాన్ టేకడి వద్ద ఈరోజు ఉన్నాము. వాళ్ళు శ్రీ విశ్వ హిందూ పరిషత్ శివ కళ్యాణ్ కేంద్ర ఆధ్వర్యంలో వారం రోజుల నుండి శ్రీమద్ భగవత్ కథ సత్సంగ్ కార్యక్రమాలు నిర్వహిస్తున్నారు. అందులోని భాగంగా ఈరోజు మహాయజ్ఞం కూడా నిర్వహించారు. అందులో ఈరోజు 108 మంది దంపతులు పాల్గొనడం ఇక్కడ విశేషం.
మన కులాలు వేరువేరుగా విడిపోతున్నాయని మన హిందూ ధర్మ ప్రకారం మనం అందరం ఒకటి అని చాటి చెప్పడానికే ఈ మహాయజ్ఞాన్ని నిర్వహించారు. మరి మనం చరిత్రని తిరిగేసి చూస్తే మనని కులాలుగా విడగొట్టి వారు మన పైన రాజ్యం మేలిన రోజులు కూడా ఉన్నాయి. అవన్నీ అందరికీ మనకు గుర్తున్న విషయమే. అలా కాకుండా కులాలుగా మనము హిందూ ధర్మాన్ని కాపాడడం మన యొక్క బాధ్యత. మనమంతా వేరు కాదు, హిందూ ధర్మ ప్రకారం మనమందరం కులాలు వేరు కాదు, మనమంతా ఒకటే అని చాటి చెప్పాలి. మన భరతమాత ముద్దు బిడ్డలమని అందరికీ తెలియాలి. ప్రపంచంలో ఎక్కడ ఏ మూల దేశాలకైనా మనము ఎవరికి అవకాశం ఇవ్వకుండా మేమంతా ఒకటే అనేలా మనము వ్యవహరించాలని కోరుకుంటూ, మన ఈ ప్రపంచంలో ప్రతి ఒక్కరికి బాధ్యత ఉంది, మన హిందూ ధర్మాన్ని కాపాడండి. మేము మా ఏకే తెలుగు మీడియా తరఫు నుండి కూడా అందరికీ అదే కోరుకుంటున్నాం. మన ఏకే తెలుగు మీడియా యూట్యూబ్ ఛానల్ ముంబైని సబ్స్క్రైబ్ చేయండి, వాచ్ చేయండి, లైక్ చేయండి, మీ బంధుమిత్రులందరితో షేర్ చేయండి.